యజ్జపల్లి గ్రామ సంకల్ప విధానేన అస్యాహ యజ్జపల్లి గ్రామ సంకల్ప విధానేన మందికుంట పులస్థ గ్రామ యజమాన్య సంకల్ప విధానేన పరిసర గ్రామ ప్రజానికానాం బంధుజనానాం సంకల్ప విధానేన అద్యకరిషే అస్య యజమాన్యాయాః సకల కార్యాः సిద్ధ్యర్థేన శుభే శోభనే ముహూర్త్యాద్యః బ్రహ్మణः ద్వితీయ ప్రాప్తేః శ్వేతవరాహ కల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమ పాదే జంబోద్వీపే భారతవర్షే భరతఖండే శతాబ్దే మేరోః దక్షిణే పార్శ్వేऽస్మిన్నే వర్తమానే వ్యవహారిక చౌరచాంద్రమానేన ప్రభవాదీనాం షష్ఠి సంవత్సరాణాం మధ్యేః శ్రీ మంగళకరాः ఇష్వావసో నామ సంవత్సరే ఉత్తరాయణే शिशिररतो माघमासे कृष्णपक्षे वासरः वासरस्तु भानुवासर भानुवासरक्तायाः शुभनक्षत्र शुभयोग शुभकर्ण एवं विशेषण विशिष्टायां शुभदिनो अस्य देवदेवस्य भगवतो महापुरुषस्य श्रीयकलाण्डकोटि ब्रह्माण्ड नायकानां श्री आवदेवर नंदीश्वर शक्ति शिवालयाः महाभिषेकानन्तरं मध्यकरिष्ये पंचामृत विभूति चंदन सेरकं सत्पिर्मदोदकं दिव्या भौम अंतरिक्ष उत्पात दुष्यकुन दुष्स्वप्न निवर्तपरैः करिष्यमाणा मंत्र तंत्र यंत्रापचार विचचूर्ण प्रयोगकरण वशीकरण मोहन स्तंभन उच्चाटन मारण बंधनादि सज्जनित उपद्रव निवारणार्थेन सूर्य चंद्र कुज बुध गुरु शुक्र शनि राहु केतु चारवशात जनित सकल दोषाणां निवारणार्थेन ज्ञानतः अज्ञानतः कृतः भगवत् भागवत अपचारादि समस्त दोष निवारणार्थेन आवदेवर नंदीश्वर शक्ति शिवालयाः परिपूर्ण अनुग्रहाण भूयादि फलेच्छितो ओम हरिः शुक्लांबरधरं विष्णुं गजवर्णं चतुर्भुजं प्रसन्नवदनं ध्यानसहितं विश्वक्षेणं तमाश्रयेत् नीलकण्ठाय ईश्वराय सदाशिवाय श्रीमन्महादेवाय परायाय विद्महे महादेवाय धीमहि रुद्रः प्रचोदयात् ॐ शन्नो मित्रस्य वरुणः सन्नो भवत्वर्यमा शन्नो इन्द्रर्बृहस्पतिः सन्नो विद्युत् शन्नो भवतु भक्तारमवते अवतु अवतु भक्तारा ॐ शान्ति शान्ति शान्तिः सन्नावात पवत मातरि स्वाहा सन्नः सवत सूर्यः अहानि सम्भवन्तु नः सागम्रात्रे प्रतिदीयताम् सहस्रशीरुषा पुरुषः सहस्राक्ष सहस्रवात् सभोमिश्वरवृत्वा अष्टादशाङ्गुला पुरुषमे वेदघं सर्व यद्भूतं यक्ष भव्या सुधामृतत्पशेषानः यदन्येनातिरोहते वेदावाणस्य महिमा अध्याय गच्छ पुरुषः विश्वभूतानि विबाधस्वा त्रिबन्धवे विबाधद्वैवुदयत्परजः आदो आदेशा भवात्मनः तद विश्वनिक्
चक्रमदे दासनाम सवे अदे तस्मा विरारजायत विराजो अधिपुरुषः सजात अङ्गरिष्यत तेन देवा अजयन्त पश्चाद्भूमिमदत्पुरः आद्य आरसयक्षये तस्मायज्ञ सर्वहुदः अमृतं रसराज्ञा अशोकस्तचक्रे वायव्यान् आर्यान् ग्राम्याक्षये तस्मायज्ञ सर्वहुदः ऋतः सामान्य जयकरे चन्दागन्धे जज्जिरे तस्मादे यदा सस्मा अजायतः यत्परशं यददः यत्वा अजायन्ते एके च भयाभिगितः गावो ओहदज्जिरे तस्मादे तस्मासूर्य अजायत मुखा इन्द्रच्छाग्निश्च प्राणाद्वायुरजायत नाभ्या आसन्तरिक्ष समवत्तद वाक्या भूमि सधस्र आत्राते कदलगागल्वयन् वेदाः वेदाम्बरसां महान्त आदित्यवरणं तमसस्तवारे सर्वाणि रूपाणि विचित्रधीरः नामानि कृत्वा विरन्मधास्ते माता पुरस्ताद्यमुराजहार चक्रप्रभित्तां भृदिष्टविष्टदः तमेवं विद्वानमृत इह भवति नान्यः पन्थान अयनाय विद्यते यज्ञेन यज्ञमाः परिवारन्त योनि मरीचीनां मदमिष्यन्ति भेदसः देवेभ्यो आतपति या देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमरुजाय ब्राह्मणे योजं ब्राह्मं जनयन्तः देवाग्रेदब्रवन्ने तस्मै वो ब्राह्मणो विद्यात् असानि रूपा क्षम्यरावृणीमहे त्वं यज्ञाय गाधं यज्ञपदहे देवी स्वस्तिरस्तु नः स्वस्तिरमानुषेभ्यः ध्वञ्जिका जपेशजा हस्तदेवदेः पञ्चजोस्मदेव ॐ शान्तिः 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 हिरण्यवर्णा हरिणे सवर्णरसहस्रजा चन्द्रां हिरण्महीं लक्ष्मीं ध्यातवेदममवहे कामावह जातवेदो लक्ष्मी मनसकामिनी यस्यां हिरण्यं विन्येयं ग्रामस्वं पुरुषानः अश्वभोर्वारदमाद्याः अश्विनाथ प्रबोधिनी श्रियं देवेण पद्मये शेर्माधेवी निषजा स्मस्मिका हिरण्य प्राकारामार्तान् ज्वलन्ति तृप्तां दर्पयन्ते पद्मे स्थितां पद्मवर्णां त्वमिह पद्मये श्रिया चन्द्रां प्रभासां यशसात् फलन्ते श्रियं लोके देवदुष्ठामधारा त्वां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेण स्वां वृणीमहे आदित्यवर्णे सभतोदितातो वनस्पतिक्ष वृक्षोऽस बिल्वः तस्य बलानि तपसानुदन्तभायान्तरायाख्य
बाह्य अलक्ष्मी उपैतो मा देव सख कीर्तिञ्च मनिवासः स्मराष्यं ददातु मे तृप्तिभासामलां ज्येष्ठां लक्ष्मीनाशयाम्यः अभृतिमृत्यं च सर्वमयनिनद मे गृहधानां ध्वमेयावत्मये श्रिया ममाहूतिं वासस्तव सीमहे अजनगुरुभवन्यस्य मयश्रें ह्रियतां यजः कर्तमेन प्रजा भूता मय सम्भव कर्तमा देवहसय मे कुले मोत्तरं भक्तमालिनी आपश्रान्त श्रिग्धाने निक्लेत मे गृहे निज देवीं मातरं प्रणं धियो हसय मे कुले आद्रां यस्करणीं वृष्टिं पिङ्गलां पद्मभालिनी चन्द्रां हिरण्मयीं लक्ष्मीं यदवेदमेव आद्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनी सूर्यां हिरण्मयीं लक्ष्मीं यदवेदमेव आवह जातवेदो लक्ष्मी मनसगामि अन्यं विन्येयं प्रबोधङ्गाबोधस्य स्मरं विन्येयं पुरुषानः पद्मप्रिये पद्मनि पद्महस्ते पद्मालये पद्मधलाय दाक्षी विश्वप्रिये विष्णुमननकाले दत्मेन मणिहन्निरत्न यासा पद्मासनस्था विपुलकटिकिता पद्मपत्राय दाक्षी गम्भीरावर्तनार्सन वितवित नृत्यभुजोच्च वीर्याः लक्ष्मी गजेन्द्रै मणिगणहृतैः स्थापिता हेमकुम्भैः नित्यं च पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ताः लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरी श्रीमन्मन्दगणाक्षलभवयभव ब्रह्मेन्द्र गङ्गाधरां तां त्रैलोक्यकुडिम्बिनीं सरिजां वन्दे मुकुन्द प्रियां सरस्वती श्रीलक्ष्मीर्णभरलक्ष्मी प्रसन्न मम सर्वदा ओम शांति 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 ओम अस्य श्रीरुद्रस्य महामन्त्रस्य अघोर ऋषिः अनुष्टुप् श्रीशङ्कम्ब सदाशिव प्रीत्यर्थे जपाभिषेके विनियोगः अग्निहोत्रात्मने अंगुष्ठाभ्या नमः दशपूर्णमासात्मने शिरसे स्वाहा चातुर्मासात्मने शिखाय वषटे निरूढपसमन्दात्मने कवचाय ज्योतिष्ठोकात्मने नेत्रत्रयाय औषटे सर्वकृत्वात्मने करतरकुष्ठाभ्या नमः अग्निहोत्रात्मने हृदयाय नमः दशपूर्णमासात्मने शिरसे स्वाहा चातुर्मासात्मने शिखाय वषटे निरूढपसमन्दात्मने कवचाय ज्योतिष्ठोकात्मने नेत्रत्रयाय औषटे सर्वकृत्वात्मने अस्राय भट् भूर्भुवस्सुवरो दिग्बन्धः ध्यानम् आपातालनभस्थलान्तभुवन ब्रह्माण्ड आविश्वरत् ज्योतिस्फाटिकलिङ्गमौलिविलञ्चे शिवम् ब्रह्माण्डा व्याप्तदेहा भविष्यत हि परुषा भाजपानाभुजङ्गैः कण्ठे कालाकवर्ताः चण्डकोदण्डहस्ताः रुद्रासी रुद्रसूक्तं प्रकटिवाभिषेके अहे एकं च सर्वान् च यातु धान्यः ये चैमाकं वृद्धा अभिथोसा वैशाखं येन ईमहे असभ्यावसस्वति नीलग्रीवाभिलोहितः उतैनं गोपादृशन्नदार्यः उतैनं विश्वाभूतानि सत्पृष्टामुडयातिनः ॐ मुडयातिनः
अधो ये अस्सत्वानो अन्तेभ्यो करन्नवः प्रमञ्चदन्मरभ्योऽद्यां योज्यां याच्यते अस्य इसवः परातो भगवो अवस्थन्दनस्तकं सहस्राक्षसदे सुदे वीर्यशल्यानामुकाशिवो नः सुमना भव विध्यन्दन कवद्धिनो विशल्यो मानवागम्बुत अने शृण्णश्रेषव आपुरस्य निसङ्गतिः एते भेदुष्टम अस्ते बभूवते धनुः तयास्मानिक्ष्पतय यक्ष्मया परिपूजा नमस्ते अस्तायुधाय ननातताय दुष्टवे कृपाभ्यामुदधे नमो बाहुभ्यां परिदन्धने वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षानां पतये नमो नमो भवन्ति ये वारिवस्कृतौषधीनां पतये नमो नमः वृक्षवीताय धावते सर्वाणां पतये नमो नमः वृक्षवीताय धावते सर्वाणां पतये नमो नमः नमः सहमानाय निव्याधिनीनां पतये नमो नमो ककुबाय निसङ्गिने शैनानां पतये नमो नमः निसङ्गिने निषदमते सत्कराणामतये त्राय च नमः सर्वाय च पशपतये च नमो नीलग्रीभाय शितिकण्ठाय च नमः कवर्दिने च युक्तकेशाय च नमः सहमानाय सततन्वने च नमो गिरिजाय च चेविष्टाय च नमो मेदुष्टमाय च श्वेतमदे च नमः अत्राय च वामनाय च नमः बृहते च वत्सीयते च नमः वृद्धाय समृद्धने च नमः अग्र्याय च प्रथमाय च श्रीक्षावल्ले नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि कृतं वदिष्यामि सत्यं वदिष्यामि तन्मा भवतु तद्वत्तारमवतु भवतु ॐ शान्ति शान्ति सारां सामसन्धानः क्षेक्षाध्याय प्रदेशमिदभिद्यामधिप्रजमध्यात्मा आवहविद्या सक्षते तथा विलोको पूर्वरूपा उत्तररूपा आकाशसन्धिः वायुसन्धानम् इत्यदि लोका आदिज्योतिषा अग्निर्पूर्वरूपा आदित्य उत्तररूपा वैद्युतसन्धाना इत्यदिज्योतिदश आचार्यपूर्वरूपा अन्देवस्युत्तररूपा विद्यासन्धिः प्रवचनगं सन्धानम् इत्यदि प्रजा अकादिप्रजा पूर्वरूपा अन्तेवावुत्तररूपा प्रजासन्धिः प्रवचनगं सन्धाना इत्यदि प्रजा तदाध्यात्मा अदराहनुपूर्वरूपा उत्तरा पशुभिः भवच्चसेन्नान्नाद्येन सुवर्गेण लोकेन यशन्दसामृषभ विश्वरूपः देव्यो देवता सम्भवुव सभेन्द्रमेधाय स्पृणोतु रम्ये गोपाय अमृतस्य देवधारण भूयासु शरीरं ये विशर्षण जिह्वमे मदवत्तमा आभ्यां भूरि विश्रवा ब्रह्मणः कोशोऽसि मेधाय विहितः रम्ये गोपाय आवहन्ति विदन्मानः पुरमात्मनः वासागंसि ममगावश्यः अन्नपानेषु सर्वदा ततो मे
श्रियमावह सोमसाम्बसवे स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा विनायन्तु ब्रह्मचारिणे स्वाहा प्रमायन्तु ब्रह्मचारिणे स्वाहा समायन्तु ब्रह्मचारिणे स्वाहा समायन्तु ब्रह्मचारिणे स्वाहा यशोजने स्वानि स्वाहा श्रेयान्वस्य सोनानि स्वाहा भगप्रवसानि स्वाहा समभगप्रविश स्वाहा तस्मिन् सहस्रसाके त्वयमृजे स्वाहा निबगारं त्वयमृजे स्वाहा यदमाप्रवतायन्ते यथवासाहाक्षरा एवं वां ब्रह्मचारिणः कातारायन्तु सर्वदा देवे स्वाहि प्रमापद्यस्व भूर्भुवः शुभर इति वा एतास्तिद्रव्याहृतयः तासामहैतां चतुर्था महाजमस्य प्रवेदयते मह इति तद्ब्रह्मा सः आत्मा अज्ञान्यान्या देवताः भूरिति वा अयं लोकः भुव इत्यन्तरिक्षः सुपरित्योऽसौ लोकः महा इत्यादित्यः आदित्येन वाव सर्वे लोको भूरिति वा अग्निः भुव इति वायुः सुवरित्यादित्यः मह इति चन्द्रमा चन्द्रमास भाव सर्वाणि ज्योतिगतिं महीयन्ते भूरिति वयर्जः भुव इति सामानि सुपरिति यजोगं चेत् महा इति ब्रह्मः ब्रह्मणा वाव सर्वे भेदा महीयन्ते भूरिति वै प्राणः इत्यपानः सुवरिति व्यानः इत्यन्ना अन्नेन वाव सर्वे प्राणा महीयन्ते रामायेदश्रदस्रश्रुतात्ता यदस्रशतस्रव्याहृतयः यो वेद स वेद ब्रह्मा वेस्मै कान्तो विवर्तते यमोहस्यकपाले भूरित्यग्नौ प्रतिष्ठति इति वायो सुवरित्यादित्ये इति ब्राह्मणे आप्नोति स्वाराज्यम् आप्नोति वनस्पतिः वाक्पदिश्चक्षुपदिः स्वात्मपति विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्मा सत्यात्मा प्राणरामं मम आनन्द शान्तिसमृतं व्रतम् इति प्राचीनायोध्योपास्वाहा देवी अन्तरिक्षो ज्योतिषोऽन्तरिक्षाः अग्निर्वायुरादित्य चन्द्रमा नक्षत्राणि आपवोषधया वनस्पतय आकाश आत्मा इत्यधिभूत आध्यात्मा प्राणव्यानोपानबुधानस्मानः चक्षुश्रोत्रमनोभाक् चर्मभागं चक्ष्वापास्ति मज्जाम् एतत् निधाय ऋषयो वाक्षते वाक्यं भवायुधगं सर्वम् निधि ओमिति ब्रह्म ओमिति मृदगं सर्व ओमित्येतदकृतिहस्मा वा आप्यो श्रावयेत्य श्रावयन्ति ओमिति सामानि गायन्ति ओगं सोमिति सहस्राणि सकं सन्ति ओमिति धरं प्रतिगुणं प्रतिगृह्णाति ओमिति ब्रह्म प्रसौति ओमिति अग्निहोत्रानुजायन्ति ओमिति ब्राह्मणः प्रवक्ष्यणाः ब्रह्म पाप्नवानिति यः पौरसिष्टिः
स्वाध्यायान्न प्रवदितव्यमाध्यान्न तद्धिपतः अहं वृक्षस्य रेरिव कीर्तिपुष्टिं गिरिरिव उद्धवमित्रो वाजिनीव स्वमृतमस्मि रविनगं संवर्षण सुमेध अमृतोक्षितः न प्रमदः आचार्याय प्रियं धनमाहृत्य प्रजातन्तुमाभ्यपश्यति सत्यान्न प्रमदतव्या धन्नमित्रस्यं वरुणः भवत्पर्यमा न इन्द्रार्बृहस्पतिः नमः ब्रह्मणे नमस्ते भायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि रथं वदिष्यामि सत्यं वदिष्यामि तन्मामावि भक्तारमावि ॐ शान्ति शान्ति शान्तिः जयाय सर्वेश्वराय सदाशिवाय हिमन्महादेवाय नमः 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 शङ्करतत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे रुद्रपत्नी च धीमहि तन्नो गौरी प्रचोदयात् अंतरिक्षं शान्तं तद्भायना शान्तं समेत शान्तं सदगं समेतं जो शान्ता साहित्येन शान्ता समेत शान्ता सदगं समेतं सर्वेश्वराय सदाशिवाय नमः विद्याय शुद्धाय दिगम्बराय तस्मै श्री नारायण शिवाय मंदाकिनी चंदन चच्युताय नंदीश्वर प्रमदनाद महेश्वराय नित्याय शुद्धाय दिगंबराय तस्मै श्री अकाराय नमः शिवाय ओम नमः शिवाय नमः ओम शिवाय नमः ओम महेश्वराय नमः ओम सांभवे नमः ओम विनायकिने नमः ओम शशेखराय नमः ओम वामदेवाय नमः ओम विरूपाक्षाय नमः ओम खबर्जने नमः ओम नीललोहिताय नमः ओम कात्वांजने नमः ओम शिविष्टाय नमः ओम अंबिकानादाय नमः ओम श्रीकंठाय नमः ओम भक्तवत्सलाय नमः ओम भवाय नमः ओम सर्वाय नमः ओम त्रिलोकेशवे नमः ओम शिवप्रियाय नमः ओम उग्राय नमः ओम बोधपतये नमः ओम स्तनये नमः ओम अहे गद्भाग्ये नमः ओम दिगंबराय नमः ओम अष्टमूर्तये नमः ओम स्वास्तिकाय नमः ओम शुद्धि विग्रहाय नमः ओम सनातनाय नमः ओम तारकाय नमः ओम परमेश्वराय नमः ओम परमार्थाय नमः ओम त्रिकाग्नि कालाय नमः ओम कालाग्नि रुद्राय नमः ओम नीलकंठाय नमः ओम मृत्युंजयाय नमः ओम सर्वेश्वराय नमः ओम सदाशिवाय नमः ओम त्रिनेत्रणे नमः ओम कैलासवाचने नमः ओम कवचने नमः ओम कठोराय नमः ओम त्रिपुरान्तकाराय नमः ओम वृषकाय नमः ओम वृषभरूढाय नमः ओम सामप्रियाय नमः ओम सर्वेश्वराय नमः ओम सदाशिवाय नमः ओम बिल्वपत्राभिगाय नमः ओम त्रिकेत्रणे नमः ओम नेत्रायुधाय नमः ओम
జ్ఞానసే నమావం వైరాగ్యాయే నమావం శ్రీ ఆవుదేవర నందీశ్వర శక్తి శివాలయా పరమేశ్వర దేవతాభ్యో నమః నానావిధ పరిమళ మంత్ర పుష్పమాలికాం సమర్పయామి యోపాం పుష్పం వేదాం పుష్పవాన్ ప్రజావాన్ పశమాన్ భవతి ఇంద్రమాపాం పుష్పం పుష్పవాన్ ప్రజావాన్ పశమాన్ భవతి యా ఏవం వేద యోపామాయ వేదాయ అగ్నేరాయ వేదాయ భవతి या एवं वेद यो नक्षत्राणामायद्रं वेद नक्षत्राणामायद्रमायद्रमान् भवति या एवं वेद योपामायद्रं वेद आयद्रमान् भवति संवत्सरो वापामायद्रमायद्रमान् भवति संवत्सरस्य आयद्रं वेद आयद्रमान् भवति आपो वै वसु नाम संवत्सरस्य आयद्रं वेद आयद्रमान् भवति योत्सनाकं प्रतिष्ठितां वेद प्रत्येक प्रतिष्ठिते राजाधिराजाय प्रसंगसाहिनी नमो भयं वै श्रवणाय कर्मे समे कामान् काम कामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय ते नमः ओम श्री वाये नमः ओम सम्मोगिने नमः कुंकुमदेव्ये नमः सौन्दर्यधारिणे नमः एकाक्षरे नमः एकनायके नमः एकरूप्ये नमः रूप्ये नमः सोलभोच्चवराज्ये नमः वृद्धस्वरूपिणे नमः सर्विण्ये नमः शंकरामजयनायके नमः मनोरमणे नमः पराशक्ते नमः योगिने नमः पापनाशवैद्ये नमः विशक्ते नमः भद्रकार्ये नमः वैष्णार्ये नमः सर्वमङ्गलार्ये नमः भक्तिप्रियाये नमः महागौर्ये नमः पुराङ्गिरे नमः पुण्यरूपाये नमः सुभद्रे नमः श्रीदेव्ये नमः राजेश्वरे नमः नारायण नमः श्रीमहालक्ष्मी नमः देव्ये नमः सुमंगल्ये नमः दिग्वंदने नमः गुणेश्वरे नमः कालिकाप्रमेश्वरे नमः दंडमारणे नमः वित्तमारणे नमः करुमारणे नमः योदाभ्ये नमः श्रीये नमः रब्धे नमः भद्राये नमः सर्वाज्ये नमः विजयाज्ये नमः जयाज्ये नमः ज्ये नमः सर्वगदाज्ये नमः कक्के नमः राज्ये नमः कमलप्रियाय नमः सरस्वत्ये नमः तमलाज्ये नमः याज्ये नमः ताज्ये नमः वर्णाज्ये नमः जाज्ये नमः शाकंभर्ये नमः शिवाज्ये नमः अवदेवर नंदीश्वर शक्ति शिवालय स्तोत्राणां शतनाम पूजां समर्पयामि स्वयंभू पाठ पढ़ना स्वयंभू जितना पाठ पढ़ते हैं अच्छा लगे मल्ला ओम राजाधिराजाय प्रज्ञावने नमः वयं वै श्रवणाय कर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय ते नमः हर हर महादेव शंभो शंकर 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 राजाधिराजाय प्रपंचधारे नमः भवाय नमः समे कामान् कामकामाय मह्यं कामेश्वराय श्रवणाय भगवेराय श्रवणाय महाराजाय ते ईश्वराय विद्महे तुलहस्ताय धीमहि तन्नो रुद्र प्रचोदयात्। हर महादेव हर महादेव हर महादेव కుంకుమంతా ఆడే పెట్టుకున్నాను తీసుకోండి ఓన్లీ ఆరు తీసుకోండి కుంకుమ ఆడే ఉంది చూడ సైడ్ లో ఆరు పెట్టి తీసుకోండి ఆరు తీసుకోండి కుంకుమ ఆరు సైడ్ లో ఉంది తీసుకోండి రెండో చేసుకోండి వెనకాల దేవుళ్ళు మళ్ళీ రండి మళ్ళా
పట్టు